नमस्कारः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे तृतीयः पाठः। जनवरी मासस्य 16 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। प्रथमपाठे व्याकरणशास्त्रे आर्थिकग्रन्थानां परम्परा विषये तेषु चर्चितानां विषयान् अधिकृत्य च अस्माभिः अधीतम्। द्वितीये पाठे वैयाकरणभूषणसारस्य मङ्गलश्लोकाः अधीताः। तत्र 5 श्लोकाः अस्माभिः दृष्टाः। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति प्रथमः श्लोकः। तत्र गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि, शिवाभिन्नं विष्णुं प्रणमामि इति अद्वैतमतानुसारेण हरिहरयोः अभेदं प्रतिपादयन् कौण्डभट्टः इष्टदेवं नमस्करोति। स्फोटरूपं, तत्र स्फोटरूपम् इति शब्दब्रह्म इत्यर्थे स्वीकृते श्रीलक्ष्मीरमणस्य विशेषणं। स्फोटः इत्यनेन शब्दः, रूपम् इत्यनेन अर्थः स्वीक्रियते चेत् नामरूपात्मकं जगत् इति जगतः विशेषणं। स्फोटरूपं जगत् यतः यस्मात् लक्ष्मीरमणात् विवर्तते तं नौमि इति अन्वयः, अथवा स्फोटरूपं लक्ष्मीरमणं नौमि यस्मात् सर्वं जगद् विवर्तते। तत्र पुनः विवर्तपदार्थस्य विषये अपि अस्माभिः ज्ञातम्। अतात्विकः अन्यथा भावः विवर्तः इत्यादिना। द्वितीये श्लोके अशेषफलदातारं भवाब्धितरणे तरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम् इति श्लोकः। शेषभूषणं प्रार्थये, पुनश्च तत्रापि शेषभूषणम् इति पदेन शिवः अपि ध्वन्यते, विष्णुरपि ध्वन्यते। तं प्रणमामि। यः अशेषफलदाता, सर्वेषां फलानाम्, ऐहिकानाम् अमुष्मिकानाम् अपवर्गरूपस्य च फलस्य प्रदाता, भवाब्धितरणे तरिहि, समुद्रस्य भवसागरस्य अतिक्रमणे नौकारूपः, तादृशं शेषभूषणं प्रार्थये शेषाशेषार्थलाभार्थं। शेषः नाम शेषावतारः पतञ्जलिः, तस्य सर्वेषाम् अर्थानां ज्ञानार्थं प्रार्थये इति श्लोकः। पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां ढुण्ढिं गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति श्लोकस्य पूर्वार्धेन नमस्कारः विधीयते। पाणिन्यादि व्याकरणशास्त्रकर्तॄणाम् आचार्याणां नमस्कारः। पितुः प्रणामः। रङ्गोजिभट्टनामकः पिता, द्वैतरूपस्य अन्धकारस्य निवर्तकः, सरस्वतीरूपश्च तादृशस्य पितुः। पुनश्च ढुण्ढि गणपतेः वन्दना विधीयते। ततः चिकीर्षितं प्रतिजानीते कौण्डभट्टः गौतमजैमिनीयवचनव्याख्यातृभिः दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति ग्रन्थस्य प्रतिज्ञा। अस्मिन् ग्रन्थे अहं सिद्धान्तान् प्रकटये। सिद्धान्तान्, कान् सिद्धान्तान्? वैयाकरणसिद्धान्तान् उपपत्तिभिः प्रकटये, साधकप्रमाणपुरस्सरम्। अस्मत् सिद्धान्ताः एव युक्ताः इत्यत्र यानि साधकप्रमाणानि तानि विस्तरेण विविच्य अस्माकं सिद्धान्तान् स्पष्टीकरोमि।
किञ्च ते सिद्धान्ताः कीदृशाः गौतम इत्यनेन न्यायसूत्रकर्ता जैमिनिः मीमांसासूत्रकर्ता तेषां व्याख्यातारः न्यायशास्त्रे मीमांसाशास्त्रे च ये बहवः ग्रन्थकर्तारः व्याख्यातारो वा तैः दूषिताः दोषत्वेन प्रतिपादिताः वैयाकरणसिद्धान्ताः तान् अहं साधकप्रमाणैः स्पष्टीकरोमि तेषां वचनानि अर्थात् मीमांसाकाराणां मीमांसाशास्त्रव्याख्यातॄणां न्यायशास्त्रव्याख्यातॄणां च वचनानि दूषये अर्थात् बाधकप्रमाणैः तान् निरस्य अस्मत्सिद्धान्तान् स्पष्टीकरोमि इति कौण्डभट्टस्य प्रतिज्ञा। अनेन अस्य ग्रन्थस्य विषयः दर्शनान्तर पूर्वपक्ष प्रतिपादनपूर्वकं व्याकरणसिद्धान्तानां प्रतिपादनम् इति अवगम्यते। ततः द्वौ श्लोकौ प्रायेण प्रक्षिप्तौ बहुषु पुस्तकेषु न दृश्येते तथापि दृष्टं वाग्देवी यस्य जिह्वाग्रे नरीनर्ति सदा मुदा भट्टोजिदीक्षितमहं पितृव्यं नौमि सिद्धये यस्य रसनायाः अग्रभागे वाचां देवी सरस्वती संतोषेण सर्वदा नृत्यति अर्थात् यस्य वचनानि अत्यन्तं विद्वत्पूर्णानि भवन्ति तादृशं पितृव्यं पितुः भ्रातरं भट्टोजिदीक्षितम् अहं सिद्धये प्रणमामि इत्येकः श्लोकः। नत्वा गणेशपादाब्जं गुरूनथ सरस्वतीं श्रीकौण्डभट्टः कुर्वेऽहं वैयाकरणभूषणम् इत्यपरश्लोकः। गुरून् गणेशं गुरून् सरस्वतीं च प्रणम्य श्रीकौण्डभट्टनामा अहं वैयाकरणभूषणं नाम ग्रन्थं रचयामि इत्यपरश्लोकः। एते श्लोकाः अस्माभिः अधीताः। सन्देहाः विद्यन्ते? अस्तु अग्रे गच्छामः। इदानीं यथा पूर्वमपि उक्तं वैयाकरणभूषणसारः भट्टोजीदीक्षितानां वैयाकरणमतोन्मज्जनकारिकाणां व्याख्यारूपः। अतः ताः कारिकाः उद्धृत्य व्याख्यानं करोति कौण्डभट्टः। सर्वदा कस्यचित् श्लोकस्य वा शास्त्रपङ्क्तेः वा व्याख्यानम् इति यदा क्रियते तत्र भागत्रयं भवति। आदौ अवतरणिका इत्युच्यते। इत्युक्ते पूर्वोक्तविचारेण सह प्रसङ्गं साधयित्वा किमर्थम् अग्रिमः भागः उच्यते इति अवतरणिका ग्रन्थः इत्युच्यते। अवतरणम् इंट्रोडक्शन, इंट्रोड्यूसिंग अ पार्ट ऑफ द श्लोक। सर्वेषु व्याख्यानग्रन्थेषु अयमेव क्रमः। अवतरणिका भागः कदाचित् भवति कदाचित् न भवेत्, किन्तु प्रायेण भवति। किमर्थम् अग्रे इदानीं सूत्रमस्ति तर्हि इदं सूत्रं किमर्थम् आरभ्यते अथवा कश्चन श्लोकः किमर्थम् इदम् आरभ्यते इति आदौ किञ्चित् पीठिकारूपेण उच्यते। तस्य अवतरणिका इति नाम। ततः मूलग्रन्थस्य उद्धृतः भागः, अनन्तरं तस्य व्याख्यानम् इत्येवं क्रमः प्रायेण आश्रीयते। अतः अत्रापि प्रथमायाः कारिकायाः इयम् अवतरणिका। प्रारिप्सितप्रतिबन्धकव्यूहोपशमनाय कृतं श्री पतञ्जलिस्मरणरूपं मङ्गलं शिष्यशिक्षार्थं निबध्नन् चिकीर्षितं प्रतिजानीते। कः प्रतिजानीते? भट्टोजीदीक्षितः स्वीये वैयाकरणमतोन्मज्जनकारिकाः इत्याख्ये ग्रन्थे एवं करोति। किं करोति? मङ्गलं कृतवान्। कीदृशं तत् मङ्गलं? श्री पतञ्जलिस्मरणरूपं मङ्गलं। कदाचित् फणिस्मरणरूपं मङ्गलम् इत्यपि पाठान्तरं विद्यते। पतञ्जलेः स्मरणरूपं मङ्गलं भट्टोजीदीक्षितेन कृतं। किमर्थं कृतं? प्रारिप्सितप्रतिबन्धकव्यूहोपशमनाय। प्रारब्धुं भट्टोजीदीक्षितस्य प्रथमकारिकायाः अवतरणं। प्रारब्धुमिष्टं प्रारिप्सितम् ईप्सितम् इत्यस्ति किल। आरब्धुम् इच्छति, प्रारब्धुम् इच्छति, प्रारिप्सितं। यत् प्रारब्धुम् इष्टं। किं प्रारब्धुमिष्टं? वैयाकरणमतोन्मज्जनं नाम ग्रन्थः। तस्य ग्रन्थस्य प्रतिबन्धकाः नाम अवरोधकाः, ये विघ्नाः, तेषां व्यूहः नाम समूहः।
विघ्नराशिः विघ्नराशेः उपशमनाय नाम शान्तये अथवा नाशाय प्रारब्धुम् इच्छति ग्रन्थमेकं प्रारब्धुम् इच्छति तस्य ग्रन्थस्य रचनावेलायां ये विघ्नाः सम्भाविताः तेषां समूहस्य नाशार्थं प्रारिप्सित प्रतिबन्धक व्यूहोपशमनाय कृतं तदर्थं किं कृतं तेन श्री पतञ्जलि स्मरण रूपं मंगलं कृतं श्री फणि स्मरण रूपम् इति केषुचित् पुस्तकेषु भवति अर्थः स एव फणि इत्यनेन फणि इत्यनेन तत्र पतञ्जलिरेव विवक्ष्यते तादृशं मंगलं तेन कृतं मंगलं तु मानसिकं वा वाचिकं वा भवति तत्तु ग्रन्थे किमर्थं निबध्यते शिष्यशिक्षार्थं निबध्नन् सर्वदा सर्वेषु ग्रन्थेषु मंगलं क्रियते एव तच्च मंगलं ग्रन्थे आदौ लिख्यते किमर्थं लिख्यते शिष्यशिक्षार्थं शिष्यापि एतद् दृष्ट्वा अस्मद्गुरुभिः मंगलं कृतम् अस्माभिरपि कर्तव्यस्य आदौ मंगलं करणीयम् इति जानीयुः इति बुद्ध्या तत् शिष्यशिक्षार्थं ग्रन्थस्य आदौ निबध्यते एवं निबध्नन् चिकीर्षितम् निबध्नन् चिकीर्षितं निबध्नंश्चिकीर्षितम् इति सन्धिः कस् सन्धिः ज्ञायते अथवा स्मर्यते यदि न ज्ञायते तर्हि दृष्ट्वा आगच्छतु कीदृशः सन्धिः निबध्नन् चिकीर्षितम् इत्यस्ति तत्र निबध्नंश्चिकीर्षितम् इति रूपं सिद्ध्यति निबध्नन् मंगलं निबध्नन् चिकीर्षितं प्रतिजानीते कर्तुमिष्टं चिकीर्षितं किं चिकीर्षितं ग्रन्थः एव चिकीर्षितः अतः मया यत् क्रियते इति प्रतिजानीते प्रतिज्ञां करोति प्रतिज्ञा इत्यनेन अत्र ग्रन्थस्य उद्देश्यकथनं यथा कौण्डभट्टेन पूर्वत्र श्लोके सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति उक्तं सा प्रतिज्ञा वैयाकरणभूषणसारस्य सा प्रतिज्ञा शास्त्रग्रन्थेषु इयं परिपाटी दृश्यते आदौ प्रतिजानीते एवं मया क्रियते इति तद्दृष्ट्या एव ग्रन्थस्य अध्ययनं कर्तव्यम् एवम् अत्र इदानीम् अस्य ग्रन्थस्य वैयाकरणमतोन्मज्जन नामकस्य ग्रन्थस्य उद्देश्यं कथयति इति सः श्लोकः एवमस्ति फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते इति मूलकारिका इत्यनेन सर्वदा वैयाकरणमतोन्मज्जनग्रन्थस्य भट्टोजीदीक्षितविरचितस्य कारिका इत्यर्थः एषा कारिका अधुना कौण्डभट्टेन व्याख्यायते फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते फणिभाषितभाष्याब्धेः फणि नाम फणिना शेषः फणि इति शेषः नाम पतञ्जलिः तेन भाषितं फणिना भाषितं फणिभाषितं किं महाभाष्यं यद्भाष्यं व्याकरणमहाभाष्यं तदेव अब्धिः नाम समुद्रः भाष्यरूपः समुद्रः यः फणिना नाम पतञ्जलिना उक्तः तस्मात् भाष्याब्धेः इति पंचमी तस्मात् शब्दकौस्तुभः उद्धृतः इत्यन्वयः फणिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्धृतः भाष्यः एव समुद्रः इत्युच्यते कथं किं साम्यं भाष्यस्य समुद्रस्य च अगाधतया दुस्तरत्वेन अमूल्यवस्तुसत्वेन च अगाधम् अत्यन्तं डीप् आळमानद् इति यदुच्यते तत् अगाधं यस्य गाधः मातुं न शक्यते द डेप्थ विच कैन नॉट बी मेजर्ड तत् अगाधम् इत्युक्ते यथा समुद्रः अगाधः तथैव भाष्यमपि अगाधं दुस्तरं तिरीतुं नौकया वा तरणेन वा अतिक्रान्तुम् अत्यन्तं दुःशकं दुस्तरत्वेन यथा समुद्रः सुलभतया तरीतुम् अशक्यः तथैव भाष्यमपि
तरीतुं कष्टं भाष्यार्थः अवगन्तुं क्लिष्टः इत्यर्थः अमूल्यवस्तुसत्त्वेन च पुनश्च समुद्रे बहूनि अमूल्यवस्तूनि रत्नादिकं लभ्यते समुद्रे तथैव भाष्ये अपि बहूनि अमूल्यवस्तूनि वस्तूनि इत्येन अर्थाः लभ्यन्ते एवम् अगाधतया दुस्तरत्वेन अमूल्यवस्तुसत्त्वेन च भाष्यस्य समुद्रेण साम्यम् अत एव भाष्याब्धिः भाष्यः एव समुद्रः इत्युच्यते तस्मात् समुद्रात् किम् उद्धृतं शब्दकौस्तुभः उद्धृतः कौस्तुभः इति मणिः वयं जानीमः महाविष्णोः वक्षसि विद्यमानः मणिः सहारवक्षस्थल कौस्तुभश्रियम् इत्येव तस्य महाविष्णोः वक्षसि यः अमूल्यः मणिः विराजते तस्य कौस्तुभः इति नाम कौस्तुभमणिः समुद्रमथनकाले समुद्रात् क्षीरसमुद्रात् आगतः तं महाविष्णुः स्वीकृतवान् इति कथा सः अब्धेरम्भसां सारमयः समुद्रस्य जलं भवति किल तस्य जलस्य सारः यदस्ति तदेव कौस्तुभमणिरूपेण बहिरागतम् इति प्रतीतिः अतः यथा कौस्तुभमणिः अस्ति तथैव शब्दकौस्तुभः इति कश्चित् ग्रन्थः एषः ग्रन्थः भट्टोजीदीक्षितैः रचितः अष्टाध्याय्याः वृत्तिग्रन्थः यथा काशिकावृत्तिः यथा वा सिद्धान्तकौमुदी तथा अष्टाध्याय्याः वृत्तिग्रन्थः भट्टोजीदीक्षितेन विरचितः शब्दकौस्तुभः इति नाम सः ग्रन्थः अधुना पूर्णतया नोपलभ्यते भागशः एव उपलभ्यते सः ग्रन्थः अपि कौस्तुभमणिः इव यथा कौस्तुभमणिः समुद्रजलस्य साररूपः तथा एषः शब्दकौस्तुभः भाष्यार्थानां सारभूतः भाष्ये ये अर्थाः उक्ताः तयेव संग्रहरूपेण कौस्तुभे उच्यन्ते इति आशयेन तस्य ग्रन्थस्य शब्दकौस्तुभः इति नाम स्वीकृतं भट्टोजीदीक्षितैः एवं यथा क्षीरसमुद्रात् देवदानवैः कौस्तुभमणिः उद्धृतः तथा भट्टोजीदीक्षितेन महाभाष्यरूपात् समुद्रात् शब्दकौस्तुभः उद्धृतः इति उपमालङ्कारः वस्तुतः उपमा न अत्र सर्वत्र रूपकालङ्कारः एव अस्ति भाष्यमेव अब्धिः भाष्यः एव समुद्रः तस्मात् समुद्रात् शब्दरूपः कौस्तुभः उद्धृतः इत्यर्थः फणिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्धृतः अर्थात् महाभाष्याधारेण शब्दकौस्तुभनामकः ग्रन्थः भट्टोजीदीक्षितेन रचितः तत्र निर्णीत एवार्थः तत्र नाम शब्दकौस्तुभे निर्णीतः सम्यक् विचार्य पूर्वपक्ष निराकरणपूर्वकं सिद्धान्ताः ये प्रतिपादिताः तत्र निर्णीतः इत्यनेन स एव अर्थः तत्र निर्णीतः अर्थः नाम धात्वादिप्रकृतीनाम् अर्थः तिङादिप्रत्ययानाम् अर्थः अन्ततो गत्वा व्याकरणस्य सिद्धान्तभूतः स्फोटः सः स्फोटः कीदृशः इति अर्थः एवम् एते सर्वेपि अर्थाः प्रकृत्यर्थः प्रत्ययार्थः स्फोटरूपः अर्थश्च कुत्र निर्णीतः शब्दकौस्तुभे निर्णीतः तत्र सः अत्यन्तं विस्तृतः ग्रन्थः शब्दकौस्तुभः तत्र सम्यक् विचार्य एते सिद्धान्ताः भट्टोजीदीक्षितैः निष्कृष्टत्वेन प्रतिपादिताः ते एव सिद्धान्ताः संक्षेपेण इह अत्र कथ्यन्ते संक्षेपः नाम कः द्विविधः संक्षेपः सम्भवति विस्तृतार्थस्य मुख्यांशकथनेन सूक्ष्मीकरणं संक्षेपः कश्चिदर्थः इदानीं पृष्ठत्रये उक्तः शब्दकौस्तुभे स एव अर्थः अत्र यदि एकेन श्लोकेन कथ्यते तर्हि सः संक्षेपः विस्तृतस्य अर्थस्य मुख्यांशकथनेन तत्र पृष्ठत्रये यद्यत् कथितं तत् सर्वमपि अत्र कथितुं तु न शक्यते तत्र मुख्यः यः अंशः स एव कथ्यते सूक्ष्मीकरणम् अत्यन्तं सूक्ष्मरूपेण कथ्यते सः संक्षेपः पुनश्च तत्र विप्रकीर्णानाम् अर्थानाम् एकत्र प्रदर्शनमपि संक्षेपः इदानीं
शब्दकौस्तुभः अष्टाध्याय्याः वृत्तिग्रन्थः। तत्र प्रथमाध्याये किञ्चिदुक्तं, तृतीयाध्याये तस्मिन्नेव विषये किञ्चिदुक्तं, सप्तमाध्याये किञ्चिदुक्तं। प्रसङ्गवशात् इदानीं त्रिषु स्थलेषु एकमेव विषयम् अधिकृत्य किञ्चिदुक्तं। तस्य सर्वस्यापि एकत्रैव यदा सङ्ग्रहः क्रियते तस्यापि संक्षेपः इति नाम। तत्र तत्र विप्रकीर्णानां दूरे स्थितानाम् अर्थानाम् एकत्र प्रदर्शनम्। इदानीं यदि एकत्र लभ्यते तर्हि केवलम् अस्य अध्ययनेन विषयस्य सर्वे अंशाः ज्ञातुं शक्यन्ते इति। द्विविधः संक्षेपः अपि अत्र क्रियते इत्यर्थः। शब्दकौस्तुभे विस्तरेण यत् प्रतिपादितं तदत्र संग्रहेण उच्यते। पुनश्च शब्दकौस्तुभे भिन्नेषु स्थलेषु यत् प्रतिपादितं तत्सर्वं संगृह्य प्रकरणानुगुणं धात्वर्थः इत्युक्ते यत्र यत्र धातोः अर्थविषये उक्तं तत्सर्वम् अत्र संगृह्यते। लकारार्थः इत्युक्ते लकाराणां विषये यत्र यत्र उक्तं तत्सर्वं संगृह्य एकत्र उच्यते इति द्विविधोऽपि संक्षेपः क्रियते। संक्षेपेण इह नाम अत्र कुत्र वैयाकरणमतोन्मज्जनम् इत्याख्ये ग्रन्थे। संक्षेपेण इह कथ्यते उच्यते। केन उच्यते? मया भट्टोजीदीक्षितेन। इयं कारिका भट्टोजीदीक्षितेन रचिता। एतत् स्मर्तव्यं। पूर्वं ये श्लोकाः ते सर्वेपि श्लोकाः कौण्डभट्टेन रचिताः। अयं श्लोकस्तु भट्टोजीदीक्षितस्य श्लोकः। किं वदति अत्र भट्टोजीदीक्षितः? महाभाष्यम् अधिकृत्य, महाभाष्यम् आधृत्य बहवः सिद्धान्ताः मया शब्दकौस्तुभे विस्तरेण प्रतिपादिताः। त एव सिद्धान्ताः अधुना संक्षेपेण अस्मिन् ग्रन्थे कथ्यन्ते इति भट्टोजीदीक्षितः प्रतिजानीते। उद्धृतः इति। इदानीम् इयम् अस्याः कारिकायाः व्याख्या। आदौ कारिकायाः अवतरणिका, तदनन्तरं कारिका, इदानीं कारिकायाः व्याख्या। कारिका भट्टोजीदीक्षितेन रचिता, अवतरणिका व्याख्या च कौण्डभट्टेन रचिता। अतः इदानीं यदुच्यते तत्सर्वं कौण्डभट्टस्य वचनम्। उद्धृतः इति। शब्दकौस्तुभ उद्धृतः। अत्र अस्माभिः इति शेषः। केन उद्धृतः? अस्माभिः नाम भट्टोजीदीक्षितेनैव शब्दकौस्तुभोऽपि रचितः। अतः मया भट्टोजीदीक्षितेन इत्यर्थः। भाष्याब्धेः शब्दकौस्तुभ उद्धृतः इत्युक्तेस्तु शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिक उत्प्रेक्षितत्वनिरासाय। इदानीम् अत्र प्रश्नः अस्ति, अस्मिन् ग्रन्थे तु सिद्धान्तानां संक्षेपः एव क्रियते। शब्दकौस्तुभस्य अयं संक्षेपः इति वक्तुं शक्यते। भाष्याब्धेः शब्दकौस्तुभः उद्धृतः इति किमर्थं वक्तव्यम्? अस्य ग्रन्थस्य कः प्रसङ्गः? शब्दकौस्तुभे यदुक्तं तदत्र संगृह्यते इत्येव वक्तव्यम्। तत्र भाष्याब्धेः शब्दकौस्तुभः उद्धृतः इति किमर्थं वक्तव्यम् इति चेत्, यदि केवलं शब्दकौस्तुभे उक्ताः अर्थाः अत्र संक्षिप्यन्ते इति एतावन्मात्रं यदि उच्यते तर्हि जनाः किं चिन्तयन्ति? कश्चित् शब्दकौस्तुभनामा ग्रन्थः अस्ति, तत्र उक्तमेव अत्र संगृह्य वदति। अस्माभिः किमर्थम् एतत् पठनीयं? किं प्रमाणम् इति पृच्छेयुः। यतोहि व्याकरणशास्त्रे प्रमाणभूताः आचार्याः त्रयः एव, पाणिनिः, कात्यायनः, पतञ्जलिः। तैः यदुच्यते तत् प्रमाणम्। अन्ये आधुनिकाः, इदानीं मया यदि कश्चित् व्याकरणग्रन्थः विरच्यते तर्हि तस्य किं वा प्रामाण्यम्? अहं यद्वदामि तद्युक्तम् अयुक्तम् इति कथं जानीमः? यदि अहं तेषाम् उक्तिः, मुनित्रयस्य उक्तिः अनुसृत्य कथयामि तर्हि मया उक्तं प्रमाणभूतं। यदि अन्यत् किमपि स्वबुद्धिबलेन स्वकल्पितं कथ्यते तर्हि अप्रमाणम्। अतः आधुनिक उत्प्रेक्षितत्वम्, आधुनिकैः उत्प्रेक्षितं किञ्चित् इति न भवेत्। भाष्याब्धेः शब्दकौस्तुभ उद्धृतः इत्युक्तेस्तु शब्दकौस्तुभोक्तानाम् अर्थानां, शब्दकौस्तुभे यद्यदुक्तं तत्सर्वमपि आधुनिक उत्प्रेक्षितं न। आधुनिकेन मया भट्टोजीदीक्षितेन उत्प्रेक्षितम्, एक्साजरेटेड्, मया स्वकपोलकल्पितं किमपि उच्यते इति न। अत एव सः किं
स्पष्टीकरोति भाष्याब्धेः शब्दकौस्तुभौ उद्धृतः अर्थात् भाष्ये ये अर्थाः उक्ताः तयेव अर्थाः शब्दकौस्तुभे उक्ताः इति स्पष्टीकरोति। तेन किं ज्ञायते भाष्यमूलकः ग्रन्थः शब्दकौस्तुभः शब्दकौस्तुभमूलकः ग्रन्थः वैयाकरणमतोन्मज्जनम् अतः भाष्ये यदस्ति तदेव अत्रापि कथ्यते इति परम्परया ज्ञातुं शक्यते। अन्यथा तन्मूलकस्य नाम शब्दकौस्तुभमूलकस्य अस्य ग्रन्थस्य नाम वैयाकरणमतोन्मज्जनस्यापि आधुनिक उत्प्रेक्षित असारत्वापत्तौ आधुनिकेन उत्प्रेक्षितं तेन असारं साररहितम् इत्यापत्तौ पाणिनीयानाम् अनुपादेयतापत्तेः पाणिनीयाः पाणिनिना प्रोक्तं पाणिनीयं शास्त्रं तदधीते यः पाणिनीयं शास्त्रम् अधीते वेत्ति वा सः पाणिनीयः पाणिनिग्रन्थानां वैयाकरणाः इत्यर्थः पाणिनीयानाम् अनुपादेयता उपादेयं स्वीकर्तुम् अर्हम् अनुपादेयम् अस्वीकार्यं स्वीकर्तुं नार्हम् इति चिन्तयेयुः। यदि भाष्यमूलः शब्दकौस्तुभः इति न कथ्यते तर्हि पाणिनीयाः वैयाकरणाः अस्य ग्रन्थस्य अध्ययने प्रवृत्ताः न भवेयुः इति किमुक्तम् आदौ भाष्याब्धेः शब्दकौस्तुभः उद्धृतः इति भट्टोजीदीक्षितेन उक्तम्। अवगतम्? किमपि न अवगम्यते चेत् कृपया पृच्छतु पुनः वदामि चिन्ता मास्तु। एवं भाष्याब्धेः शब्दकौस्तुभ उद्धृतः इत्युक्तिस्तु शब्दकौस्तुभोक्तानाम् अर्थानाम् आधुनिक उत्प्रेक्षितत्वनिरासाय अन्यथा तन्मूलकस्य शब्दकौस्तुभमूलकस्य अस्य ग्रन्थस्यापि अर्थात् वैयाकरणमतोन्मज्जनस्यापि आधुनिक उत्प्रेक्षित असारत्वापत्तौ पाणिनीयानाम् अनुपादेयतापत्तेः पाणिनीयैः स्वीकर्तुं पाणिनीयाः न स्वीकुर्युः इत्यर्थं तथा उच्यते। तत्र निर्णीतः इत्युक्तिः इतोपि अधिकं जिज्ञासुभिः शब्दकौस्तुभे द्रष्टव्यम् इति ध्वनयितुं तत्र निर्णीतः तत्र निर्णीत एवार्थः यः अर्थः तत्र निर्णीतः निर्णयं कर्तुं केवलं कथनं भिन्नं निर्णयः भिन्नः। इदानीम् अस्मिन् ग्रन्थे सः केवलं सिद्धान्तं कथयति सः सिद्धान्तः कथं प्राप्तः तत्र किं किं कः पूर्वपक्षः तस्य निराकरणं कथम् इत्यादि नोच्यते वैयाकरणमतोन्मज्जने किन्तु शब्दकौस्तुभे उच्यते निर्णयं कर्तुं तत्सर्वम् अपेक्षितं to decide something you have to have the proofs तत्सर्वमपि तत्र निर्णीतः नाम शब्दकौस्तुभे निर्णीतः। अतः इतोप्यधिकं जिज्ञासुभिः ये वैयाकरणमतोन्मज्जने यदस्ति तदपेक्षया अधिकं ज्ञातुम् इच्छन्ति ते कुत्र पश्येयुः शब्दकौस्तुभे पश्येयुः इति ध्वनयितुं तत्र निर्णीतः इत्युक्तिः। प्रकृतग्रन्थस्य नाम वैयाकरणमतोन्मज्जनस्य सिद्धान्तकथने एव तात्पर्यं कः सिद्धान्तः इत्येव उच्यते न तु तत् साधनयुक्तिप्रदर्शने कथमयं सिद्धान्तः लब्धः इति अत्र नोच्यते। साधनयुक्तिः प्रमाणञ्च जिज्ञासवः ये एतत् सर्वं ज्ञातुमिच्छन्ति ते किं कुर्युः शब्दकौस्तुभमेव पठेयुः अथवा व्याख्यारूपं भूषणं पठेयुः। अत्र एतत् स्मर्तव्यं चतुस्सप्ततिभिः कारिकाभिः 74 कारिकाः सन्ति तत्र मतान्तरनिराकरणपूर्वकं वैयाकरण अभिमतपदार्थाः दीक्षितेन निरूपिताः। अस्मिन् ग्रन्थे वैयाकरणमतोन्मज्जन नामके ग्रन्थे चतुस्सप्ततिः 74 कारिकाः एव सन्ति तत्र पदार्थाः निरूपिताः। तासु कारिकासु 11 कारिकाः हरिग्रन्थात् हरिग्रन्थः नाम हरिः इत्यनेन सर्वत्र भर्तृहरिः स्वीक्रियते। हरिग्रन्थः वाक्यपदीयं वाक्यपदीयस्य 11 कारिकाः अत्र उद्धृताः। एका कारिका तन्त्रवार्तिकात् उद्धृता तन्त्रवार्तिकम् इति मीमांसाग्रन्थः तत्रत्या एका कारिका अत्र उद्धृता अतः 12 कारिकाः अन्यस्मात् ग्रन्थात् उद्धृताः। ततोऽन्याः 62 कारिकाः भट्टोजीदीक्षितेन स्वयं निर्मिताः
अस्मिन् ग्रन्थे निबद्धाः तेषां व्याख्यानम् अधुना कौण्डभट्टेन भूषणसारे क्रियते। अवगतम्? भूषणसारः शब्दकौस्तुभस्य अपि तु वैयाकरणमतोन्मज्जनकारिकद्वयोः व्याख्यानं वा? न न न, वैयाकरणमतोन्मज्जनस्यैव व्याख्यानं। शब्दकौस्तुभस्य नास्ति। न न न, शब्दकौस्तुभस्य न। शब्दकौस्तुभः अत्यन्तं विस्तृतः ग्रन्थः, स एव अष्टाध्याय्याः व्याख्यारूपः। तस्य व्याख्यानं नास्ति अत्र, केवलम् अत्र यदुक्तं तत् शब्दकौस्तुभे भट्टोजीदीक्षितैः विस्तरेण प्रतिपादितम् इत्येव। अधुना ग्रन्थस्य प्रथमं प्रकरणं प्रविशामः। धात्वर्थनिर्णयः इति प्रथमं प्रकरणम्। वाक्ये क्रिया प्रधानं। प्रायेण सर्वेषु सिद्धान्तेषु यद्यपि नैयायिकाः अन्यथा वदन्ति तथापि क्रियायाः प्राधान्यं तु अस्त्येव। यत्किमपि वाक्यं भवतु तत्र क्रिया एव प्रधानं भवति। अत एव वैयाकरणैः कात्यायनेन उच्यते एकतिङ् वाक्यं। वाक्यं नाम किम्? पदसमूहः वाक्यम् इति सामान्यतया उच्यते, किन्तु यस्य कस्यापि अथवा येषां कथञ्चित् पदानां समूहः वाक्यम् इति नाङ्गीक्रियते। तत्र एकतिङ् वाक्यं यदि पूर्णं भवेत् तर्हि एकं तिङन्तं नाम एकं क्रियापदं भवेदेव। क्रियापदेनैव वाक्यं सम्पूर्णं भवति। क्रियया एव अन्येषां सर्वेषां पदार्थानाम् अन्वयः भवति इति सिद्धान्तः। अतः वाक्ये क्रिया प्रधानं। क्रिया उच्यते धातुभिः, अतः धातोः कः अर्थः इति निर्णेतव्यं। यद्यपि धात्वर्थनिर्णयः इति अस्य प्रकरणस्य नाम, तथापि अत्र धातोः कः अर्थः, तिङ् प्रत्ययानां कः अर्थः, वाक्यस्य शाब्दबोधः कथं भवति इति बहवः अंशाः अस्मिन् प्रकरणे कथ्यन्ते। आदौ परिचयः। धात्वर्थनिर्णये साक्षात् ग्रन्थप्रवेशात् पूर्वम् अन्येषां केषाञ्चिदंशानां परिचयः प्राप्तव्यः अस्माभिः। मूलतः केषाञ्चित् पदानां, पारिभाषिकाणां पदानाम् अर्थः अवगन्तव्यः। ततः एव वयम् अवगन्तुं शक्नुमः। ग्रन्थे ये अंशाः कथ्यन्ते तेषाम् अवगमनं तदैव सिद्ध्यति। अतः आदौ किञ्चित् परिचयः। पदं द्विविधं भवति। संस्कृते यत्किमपि पदं भवतु द्विविधं। सुप् तिङन्तं पदम् इति सूत्रम्। अतः पदं सुबन्तं भवति अथवा तिङन्तं भवति। पदसमूहः वाक्यम् इति नैयायिकाः वदन्ति। केवलं पदानां समूहः इति न, तेषामपि अस्ति। योग्यता सन्निधिः, आकाङ्क्षा योग्यता सन्निधिः इति सर्वं भवेत्, तदैव वाक्यं भवति इत्यस्ति। तथापि पदसमूहो वाक्यम् इति तेषां कथनं। वैयाकरणमते तु एकतिङ् वाक्यम् इति उच्यते वार्तिककारेण। यत्र वाक्यं भवति तत्र वाक्यात् अथवा शब्दैः अर्थस्य बोधः अवगमनं भवति, तस्य शाब्दबोधः इति नाम। यया प्रक्रियया अस्माभिः अर्थः बुध्यते अथवा अवगम्यते। So that process through which we understand the meaning of a word or a sentence is called shabdabodha. Shabdabodhah iti nama. शाब्दबोधस्य प्रक्रिया। शाब्दबोधः कथं भवति इति एषा प्रक्रिया न्यायशास्त्रे, मीमांसाशास्त्रे, व्याकरणशास्त्रे च विचारिता। शाब्दबोधस्य कीदृशी प्रक्रिया इति तत्र परस्परं मतभेदाः सन्ति। नैयायिकानां मते शाब्दबोधस्य प्रक्रिया भिन्ना, मीमांसकानां मते भिन्ना, व्याकरणस्य मते च भिन्ना भवति। अतः आदौ वयं संक्षेपेण जानीमः। वैयाकरणाः किं वदन्ति,
नैयायिकाः किं वदन्ति, मीमांसकाः किं वदन्ति इति आदौ संक्षेपेण ज्ञातव्यम्। एतद् ज्ञायते चेत् ग्रन्थस्य अवगमनं सारल्येन भवति। आदौ वैयाकरणसिद्धान्तः अयमेव अस्माकं सिद्धान्तः। एतदेव पुनः अग्रे ग्रन्थे कथ्यते, बहुभिः प्रमाणैः साध्यते, किन्तु सिद्धान्तस्तु ज्ञातव्यः। एतत् स्मर्तव्यमेव, परीक्षार्थमपि वैयाकरणाः इति कारणेनापि अस्माकं सिद्धान्तः कः इति स्पष्टं ज्ञातव्यं। कथं साध्यते इति अनन्तरं, किन्तु कः सिद्धान्तः, किमुच्यते अस्माभिः इति प्रथमं ज्ञातव्यम्। अत्र धात्वर्थविषये वैयाकरणानां सिद्धान्तः अस्ति, धात्वर्थः फलं व्यापारश्च। यः कोऽपि धातुः भवति तस्य द्वौ अर्थौ भवतः, एकं फलम् अपरः व्यापारः इति। यथा पच् इति धातुः अस्ति, पचति, पच् इति धातुः, तेन धातुना किमुच्यते इति यदि चिन्तयामः, तत्र कश्चित् व्यापारः अस्ति। अर्थात् इदानीम् एकं पात्रं स्वीक्रियते, चुल्याः उपरि स्थाप्यते, चुल्ली ज्वाल्यते, तत्र कश्चित् पदार्थः स्थाप्यते, जलं योज्यते, एवं बह्व्यः क्रियाः सन्ति। So there are several actions involved in something which we call cooking. पचति इति वक्तुं व्यापारः नाम क्रियाविशेषाः सन्ति, तत्सर्वमपि पच् इति धातुना उच्यते। किञ्च तेन विक्लित्तिः इति फलं, तेन किं भवति, पचति इति कदा उच्यते, कश्चित् पदार्थः अस्ति, उदाहरणार्थं तण्डुलाः, शुष्कतण्डुलाः सन्ति। कदा पचति इति प्रयोगः भवति, यदा ते तण्डुलाः जले पक्वाः, विस्तृताः भवन्ति, मृदु भवन्ति, पृथु भवन्ति। वेन्द सादं वेगर्दन्न एन्न, तस्य विक्लित्तिः इति नाम। विक्लित्तिः नाम वेगर्द, द थिंग act or the state of being cooked, तदेव फलं। पच् इति धातुः यदा उपयुज्यते तदा तत्र विक्लित्तिः फलं, तेन किं सिद्ध्यति, धातुना विक्लित्तिरूपं फलं सिद्ध्यति। नाम यत्किञ्चित् वस्तु भवति तत् मृदु भवति, किञ्चित् पृथु भवति, विस्तृतं जलस्य योजनेन पृथु भवति, मृदु च भवति, तदेव विक्लित्तिः इत्युच्यते। विक्लित्तिः फलं। पच् इति या क्रिया अस्ति तस्याः विक्लित्तिः फलं। तां विक्लित्तिं साधयितुं काश्चन क्रियाः आवश्यक्यः, यथा अधिश्रयणम्। अधिश्रयणं नाम चुल्याः उपरि पात्रस्य आरोहणं, काष्ठज्वालनं, पुरातनकाले अग्नेः, इदानीं तु ग्यास् स्टव् अस्ति चेत् तस्य ज्वालनम्, उदकसेचनं, प्रायेण उदकं विना पाकं न भवति, अतः उदकसेचनम् इत्यादिः व्यापारः। एवं पच् इति धातौ भागद्वयम् अस्ति। एकं तु तेन तया क्रियया यत् फलं सिद्ध्यति, किञ्च सा क्रिया एव। So there are two things to a dhatu. One is the resultant, what happens if the action is completed, and the second is the action itself, what are the different steps to be carried out to achieve that resultant. Evam phalam vyaparah iti dvayamapi dhatoh arthah iti vayyakaranaanam siddhantah. Yada yakopi pach iti dhatoh kanchid yatkinchid rupam prayunkte तदा तेन धातुना विक्लित्तिरूपं फलमपि बुध्यते, तदनुकूलः व्यापारः। विक्लित्यनुकूलः यः कोऽपि व्यापारः सः सर्वोऽपि व्यापारः बुध्यते। एवमेव इदानीं गम् गच्छति इति यदा प्रयोगं कुर्मः तत्र धात्वर्थः उच्यते उत्तरदेशसंयोगानुकूलः व्यापारः गमधातोरर्थः। अर्थात् किं गच्छति इत्यस्य किं फलम्, अहम् इतः शालां गच्छामि इति यदि प्रयोगः तर्हि उत्तरदेशसंयोगः, तस्याः क्रियायाः फलं किं, शालाप्राप्तिः। यदि शालां गच्छति तर्हि शालाप्राप्तिः, यदि गृहं गच्छति तर्हि गृहप्राप्तिः, यदि देवालयं गच्छति तर्हि देवालयस्य प्राप्तिः, देवालयेन संयोगः। अत्र सर्वत्र उत्तरदेशः,
अयं देशः अहम् आदौ कस्मिंश्चित् देशे अस्मि ततः अन्यत्र गच्छामि सः अन्यः प्रदेशः उत्तरदेशः इत्युच्यते उत्तरदेशेन संयोगः शालासंयोगो वा गृहसंयोगो वा देवालयसंयोगो वा फलं गमधातुना किं साध्यते एकस्मात् देशात् अपरदेशस्य संयोगः साध्यते अस्मिन् देशे अस्मि चेत् अन्येन देशेन संयोगः गम इति धातुना साध्यते तदनुकूलः पादचलनादिः यदि गन्तव्यं यदि उत्तरदेशेन संयोगः साधनीयः तर्हि तत्र कश्चित् व्यापारः क्रिया अपेक्षिते कीदृशी क्रिया पद्भ्यां गमने पादचलनादिः व्यापारः अन्ये यानेन गमने यानस्य चालनमेव व्यापारः केनचित् व्यापारेण एतत् फलं सिद्ध्यति एवम् उत्तरदेशसंयोगरूपं फलं तदनुकूलः व्यापारः इति द्वयमपि गमधातोरर्थः एकं क्षणम् आगच्छामि खादति इति धातुरस्ति कः अर्थः खाद धातोः गलबिलाधसंयोगानुकूलः व्यापारः खाद धातोरर्थः इत्युच्यते किं भवति यदा यत्किमपि वस्तु खादति इति प्रयोगः तर्हि किं फलं तस्य तद्वस्तु गलबिलं नाम कण्ठः इत्यर्थः कण्ठस्य कण्ठकुहरं the oral cavity or the what we call the esophagus galabilam tatra kanthe यः प्रदेशः तत्र संयोगः भवति to send something when you say you eat it means the whatever object it enters your digestive canal ityeva arthah तेन बुभुक्षा निवृत्तिः भवतु वा न वा अन्यत् किमपि फलं सिद्ध्यतु वा न वा खादति इति प्रयोगः कदा क्रियते यदा किञ्चित् वस्तु गलबिलाधसंयोगं प्राप्नोति तदा तदेव फलं खाद इति धातोः तदनुकूलः इदानीं यदि तत् फलं साधनीयं तर्हि गला इत्युक्ते तत् डैजेस्टिव् गला इत्युक्ते एव गलः कण्ठः गलबिलम् इति तस्य what we call the throat cavity इत्युच्यते तस्य कण्ठः इत्यनेन बहिः प्रदेशः उच्यते गलबिलम् इति अन्तः the space is called गलबिलं तत्र अधः संयोगः अधः गच्छति किल अन्तः यदस्ति तद् बहिरागच्छति तदापि गलबिलस्य संयोगः किन्तु तद् वमनम् इत्युच्यते न तु खादनम् एकपदमेव गलबिलः इति आम् गल इति बिलम् इति गलस्य बिलं गलबिलम् बिलम् इति रन्ध्रः इत्यर्थः कण्ठे यः रन्ध्रः अथवा यद्बिलं गलस्य बिलं गलबिलं तत्र अधः संयोगः अर्थात् अधः गच्छन् तत्र संयोगं प्राप्नोति तत् फलं साधयितुं किं क्रिया आवश्यकी कीदृशी क्रिया मुखप्रवेशनं मुखे स्थापनीयं चर्वणीयं जिह्वासञ्चलनं कर्तव्यम् एषः सर्वोऽपि व्यापारः अतः गलबिलाधसंयोगः फलं तदनुकूलः व्यापारः फलं व्यापारः उभयमपि खाद् इति धातोः अर्थः जीवति इत्यस्ति कः अर्थः प्राणधारणानुकूलः व्यापारः प्राणधारणं जीवप्राणधारणे इति धातुः प्राणधारणानुकूलः व्यापारः तत्र किं फलं प्राणधारणं फलं प्राणाः धार्यन्ते देहे एव धार्यन्ते दुधायि धारणपोषणयोः देहे प्राणानां धारणम् एव जीवधातोः फलं कथं सिद्ध्यति तत् फलं हृदयस्पन्दनं रक्तसञ्चलनम् इत्यादि यदा शरीरस्य सर्वाः प्रक्रियाः चलन्ति तदैव प्राणधारणं सम्भवति एवं स सर्वोऽपि व्यापारः यदि व्यापारः नास्ति तर्हि फलं न सिद्ध्यति अतः एव यदि हृदयस्पन्दनं नास्ति तर्हि प्राणधारणं न भवति जीवति इति प्रयोगः न भवति अतः फलं व्यापारः इति द्वयमपि धातोरर्थः धात्वर्थः फलं व्यापारश्च अवगतम्
सर्वेषु धातुषु एतत् सम्भवति। सर्वेषां धातूनां अवगतम्? अवगतं भगिनि। एवं फलं व्यापारः द्वयमपि धातुना बोध्यते। धातोः परं ये प्रत्ययाः सन्ति तिङ् प्रत्ययाः, अत्र तु तिङ् प्रत्ययानामेव विचारः क्रियते। अन्येपि प्रत्ययाः भवन्ति कृदादयः, तेषाम् अर्थः अस्मिन् प्रकरणे न विचार्यते। तिङ् प्रत्ययानां, यतोहि तिङन्तः एव प्रधानः, एकतिङ् वाक्यम्, अतः तिङ् प्रत्ययाः सन्ति। तेन तिङ् प्रत्ययेन किं बोध्यते? तिङर्थः कर्तृ कर्म संख्या कालाः। कर्ता यः कार्यं करोति सः, अथवा कर्म संख्या वचनं, कालः वर्तमानः भूतः भविष्यत् इत्यादि, एषः सर्वोऽपि तिङ् प्रत्ययस्य अर्थः। यथा पचामि इत्युक्ते भागद्वयमस्ति, पच् इति धातुः, मिप् इति प्रत्ययः। तत्र धातुना विक्लित्यनुकूलः व्यापारः, विक्लित्तिः फलं, तदनुकूलः व्यापारश्च धातुना ज्ञायते। मिप् प्रत्ययेन किं ज्ञायते? पचामि लट्लकारस्य प्रत्ययः, अतः वर्तमानकालः प्रत्ययेन ज्ञायते। यदि प्रत्ययः नास्ति तर्हि केवलं पच् इत्युक्ते कः कालः वक्तुं न शक्यते, अतः वर्तमानकालः प्रत्ययस्य अर्थः। एकत्वसंख्या मिप् इति एकवचनप्रत्ययः, अतः पचामि इत्यनेन एकत्वरूपा संख्या अपि ज्ञायते। किञ्च पचामि इत्युक्ते पाककर्ता अहं कर्ता, अतः कर्ता अपि ज्ञायते। एवं कालः संख्या कर्ता च तिङ् प्रत्ययेन ज्ञायते। फलं व्यापारश्च धातुना ज्ञायते। यत्र पच्यन्ते, तण्डुलाः पच्यन्ते इति कर्मणि प्रयोगः, अयं तु कर्तरिप्रयोगः। किमर्थं कर्तरिप्रयोगः? कर्ता प्रत्ययेन ज्ञायते, अत एव सः कर्तरिप्रयोगः। यत्र कर्मणि प्रयोगः क्रियते, पच्यन्ते तण्डुलाः पच्यन्ते, तत्र स एव धातुः, धातुना समानः अर्थः। विक्लित्तिः फलं, तदनुकूलः व्यापारः धातोरर्थः। लकारः अस्ति, स एव लट्लकारः, वर्तमानकालः। बहुत्वसंख्या, तत्र यः प्रत्ययः, न तु तिप्रत्ययः, झ प्रत्ययः, अत्र टङ्कणदोषः, झ इति प्रत्ययः, तेन किं ज्ञायते? बहुत्वसंख्या ज्ञायते। बहवः तण्डुलाः पच्यन्ते, न तु एकः इति संख्या ज्ञायते। पुनश्च कर्म ज्ञायते। अत्र पच्यन्ते इत्यनेन कः पाकं करोति? मया पच्यन्ते वा, त्वया पच्यन्ते वा, मात्रा पच्यन्ते वा, कर्तुः प्रतीतिः न भवति अस्मिन् प्रयोगे। किं ज्ञायते? पच्यन्ते इत्यनेन कर्म, तण्डुलाः यत्किमपि वस्तु प्रथमपुरुषे युष्मदस्मद्भिन्नं कर्म इत्येव ज्ञायते। कर्मविषयकमेव ज्ञानम् उत्पद्यते, न तु कर्तृविषयकम्। अतः कर्तरिप्रयोगे तिङ् प्रत्ययेन कर्ता बुध्यते, कर्मणि प्रयोगे कर्म बुध्यते। उभयत्रापि कालः संख्या च ज्ञायते। एवं तिङ् प्रत्ययस्य अर्थः कर्ता अथवा कर्म, उभयोः युगपत् न भवति। कर्ता उच्यते अथवा कर्म उच्यते। संख्या कालश्च तिङ् प्रत्ययस्य अर्थः। फलं व्यापारश्च धात्वर्थः। कर्तृकर्मसंख्याकालाः तिङर्थाः। इदानीं शाब्दबोधः। किञ्चित् वाक्यं श्रूयते चेत् व्याकरणसिद्धान्ते कथं शाब्दबोधः भवति, कथम् अर्थस्य अवगमनं भवति। फलं व्यापारश्च धात्वर्थः इत्युक्तं, तत्र व्यापारः प्रधानं, फलापेक्षया व्यापारस्य प्राधान्यं। The most important part of a sentence is vyapara or the action. Okay? Phalam vyapare visheshanam. So visheshanam visheshyam, vishesyam sarvada pradhanam, tasya visheshanam bhavati. Phalam dhatvarthaha yat phalam bhavati tat vyaparam prati visheshanam. Ataeva viklittihi phalam viklityanukulah vyaparaha. विक्लित्तिं यत् प्रयोजयति तादृशः व्यापारः, विक्लित्यनुकूलः व्यापारः।
अतः फलं व्यापारं प्रति विशेषणम् कर्ता यदुच्यते कर्ता केन उच्यते तिङ् प्रत्ययेन आख्यातः इत्यनेन तिङ् प्रत्ययः एव उच्यते अतः तिङर्थः कर्ता कर्ता अपि व्यापारं प्रति विशेषणम् तत्कर्तृकः यथा चैत्रः तण्डुलं पचति इत्येति अस्ति तर्हि विक्लित्यनुकूलः व्यापारः चैत्रकर्तृकः व्यापारः सो चैत्रेण निर्वर्त्यमानः व्यापारः इति कर्ता अपि व्यापारं प्रति विशेषणम् कालः वर्तमानकालिकः व्यापारः अथवा भूतकालिकः व्यापारः एवं फलं कर्ता कालश्च व्यापारं प्रति विशेषणं व्यापारः प्रधानं व्यापारे त्रीणि विशेषणानि फलं कर्ता कालः कर्ता कालश्च तिङ् प्रत्ययेन ज्ञायते फलं धातुना ज्ञायते इतोपि एकः अस्ति कर्म अस्ति यदि कर्म भवति तर्हि कर्म फलं प्रति विशेषणं so karma is always related to the phala because यदि तण्डुलान् पचति इति उच्यते तर्हि तत्र पच धातुना भागद्वयम् अस्ति विक्लित्तिः अस्ति विक्लित्यनुकूलः व्यापारः तत्र व्यापारः कुत्र अस्ति कर्तरि विद्यते यथा माता पचति इत्यस्ति चेत् तत्र यः व्यापारः अधिश्रयणं चुल्याः ज्वालनम् उदकसेचनम् इत्यादि सर्वं कुत्र दृश्यते मातरि दृश्यते अतः माता एव कर्त्री व्यापाराश्रयः कर्ता फलं कुत्र दृश्यते विक्लित्तिः नाम तत् मृदुभवनं शिथिलीभवनं पृथुभवनं वा कुत्र दृश्यते तण्डुलेषु दृश्यते अतः फलाश्रयः कर्म सर्वदा एतत् स्मर्तव्यं व्यापाराश्रयः कर्ता फलाश्रयः कर्म okay so कर्म फलं प्रति विशेषणम् अतः फलेन अन्वेति इत्यर्थः संख्या अस्ति तिङ् प्रत्ययेन यदा संख्या उच्यते सा संख्या कुत्र अन्वेति कर्तुः कर्मणः वा विशेषणं यथा पचति इत्युक्ते एकत्वसंख्या किम् एकत्वं कर्ता कर्ता एकः इति अवगम्यते एवं पचामः इत्युक्ते वयं बहवः पाककार्यं निर्वर्तयामः अतः कर्तारः कर्तॄणां संख्या एव ज्ञायते अथवा यदि तण्डुलाः पच्यन्ते इत्युच्यते मात्रा तण्डुलाः पच्यन्ते तत्र बहुत्वरूपः यः अर्थः सः कर्त्रा न अन्वेति माता तु एका एव किन्तु कर्मणा अन्वेति कर्मणि प्रयोगे संख्या कर्मणा अन्वेति कर्तरि प्रयोगे कर्त्रा अन्वेति व्यापार मुख्य विशेष्यक शाब्दबोधः अस्माकं सिद्धान्तः पुनः वदामि अवगम्यते पचति अथवा इति यदि प्रयोगः तत्र भागद्वयम् अस्ति एकः धातुः अपरः तिङ् प्रत्ययः तस्यैव आख्यातः इति नाम धातोः अर्थद्वयं फलम् इति एकः अर्थः व्यापारः इति अपरः अर्थः तिङ् प्रत्ययस्य कर्ता अर्थः कर्म अर्थः कर्ता अथवा कर्म संख्या कालः इत्येवं कर्तृकर्मसंख्याकालाः तिङर्थाः फलव्यापारौ धात्वर्थः एतेषु सर्वेषु अर्थेषु किं प्रधानम् एतत् स्मर्तव्यम् एते सर्वे अर्थाः स्वतन्त्राः न they are not independent meanings I mean to understand something they are all interrelated सर्वेषां परस्पर सम्बन्धः भवति सः सम्बन्धः एव शाब्दबोधः इत्यनेन उच्यते कथं परस्परं सम्बन्धः एते सर्वे अर्थाः ज्ञायन्ते इति सत्यम् एतेषाम् अर्थानां परस्परं सम्बन्धः कीदृशः भवति इति शाब्दबोधे उच्यते तत्र वैयाकरणैः उच्यते एतेषु सर्वेषु अर्थेषु व्यापारः प्रधानं धात्वर्थः व्यापारः एव प्रधानं that is the most important of important meaning it is विशेष्य
द फाइनल विशेष्य इज व्यापार तत्र व्यापारेण सह अन्येषां कथं सम्बन्धः फलं व्यापारे विशेषणं विक्लित्यनुकूलः व्यापारः उत्तरदेशसंयोगानुकूलः व्यापारः प्राणधारणानुकूलः व्यापारः एवं द फलस्य सर्वदा व्यापारे विशेषणत्वं भवति कर्ता अपि व्यापारे अन्वेति विशेषणत्वेन चैत्रकर्तृकः व्यापारः मत्कर्तृकः व्यापारः इत्यादि कर्ता व्यापारे विशेषणम् कर्म व्यापारे न अन्वेति द ऑब्जेक्ट is not directly related to the व्यापार इदानीं तण्डुलाः सन्ति तथा अधिश्रयणं काष्ठज्वालनम् इत्यादि व्यापारः तयोः साक्षात् सम्बन्धः नास्ति कुत्र सम्बन्धः फले नाम विक्लित्तौ सम्बन्धः तण्डुलेषु विक्लित्तिः दृश्यते विक्लित्यनुकूलः व्यापारः पच धातुना उच्यते अतः कर्म फले अन्वेति फलं व्यापारे अन्वेति संख्या कर्तरि अथवा कर्मणि कर्तरि प्रयोगे कर्तरि अन्वेति कर्मणि प्रयोगे कर्मणि अन्वेति अतः संख्यायाः साक्षात् व्यापारे अन्वयः नास्ति व्यापारः अथवा क्रिया सर्वदा एका एव इट इज ऑलवेज एक्शन इज जस्ट वन ओके सो तिङ् प्रत्ययेन या संख्या उच्यते सा व्यापारे साक्षात् नान्वेति कर्तरि अथवा कर्मणि अन्वेति कालस्तु साक्षात् व्यापारे एव विशेषणं पचति इत्युक्ते वर्तमानकालः कस्य पाकरूप व्यापारस्य वर्तमानत्वं न तु कर्तुः यदि कर्तुः कर्त्रा अन्वेति कालः तर्हि यावत् माता जीवति तावत् माता पचति इति प्रयोगः स्यात् तथा प्रयोगस्तु नास्ति यदा सा पाक व्यापारे निरता तदैव पचति इति प्रयोगः अतः कालः साक्षात् व्यापारे एव अन्वेति इदं सर्वम् अनुभवसिद्धं संख्या कर्तरि अन्वेति इत्यपि अनुभवसिद्धं कालः व्यापारे अन्वेति इत्यपि अनुभवसिद्धम् एवं वैयाकरणसिद्धान्ते शाब्दबोधे व्यापारः प्रधानं फलं कर्ता कालश्च व्यापारे विशेषणं कर्म फले विशेषणं संख्या कर्तरि कर्मणि वा विशेषणम् अवगतं वा स्पष्टम् अस्तु पुनः पुनः एतदुच्यते चिन्ता मास्तु ग्रन्थस्य अध्ययनसमये पुनः पुनः स्मरणं किन्तु एते मूलभूताः अंशाः अस्मिन् प्रकरणे अवश्यं स्पष्टं ज्ञातव्याः एकम् उदाहरणं पश्यामः चैत्रः पचति इति वाक्यम् अस्मात् वाक्यात् कीदृशः अर्थः भवति कथम् अस्माभिः अवगम्यते अर्थात् कः शाब्दबोधः व्याकरणप्रक्रियायां चैत्रः पचति किं प्रधानं भवती एव वदतु इदानीं अत्र पचति इत्येव प्रमाणं तत्र किं प्रधानं पचति इत्यत्र षड् अर्थाः सन्ति पच धातुना विक्लितिरूपं फलं तदनुकूलः व्यापारः ज्ञायते तिङ् प्रत्ययेन चत्वारः अर्थाः ज्ञायन्ते तत्र किं व्यापारः कीदृशः व्यापारः व्यापारे किं किं विशेषणं भवति व्यापारे व्यापारस्य विशेषणं फलं भवति किं फलम् अत्र ईटिंग इज द फलं न पचति ईटिंग इज नॉट द फल पाककार्यस्य किं फलं पाककार्यस्य एकनिमिषं भगिनि पाककार्यस्य फलं तु टक्कुनु சொல்ல வர மாட்டேங்குது विक्लित्तिः फलं न तु ईटिंग यद्यपि सत्यं लोके पाकस्य किं फलम् इत्यनेन भोजनं फलं किन्तु
अत्र शास्त्रे सः अर्थः न स्वीक्रियते। यः कोऽपि तत् पदार्थं खादतु अथवा न खादतु, यदि खादनार्हं नास्ति मया पक्वं तर्हि कोऽपि न खादेत्, किन्तु पचति इति प्रयोगस्तु भवति किल। यद्यपि यः कोऽपि खादति अथवा न खादति, पचति इति प्रयोगस्तु भवत्येव। अतः फलं किं, विक्लित्तिः, वेगर्द्, वेगर्द् फलम्, अतः विक्लित्तिः फलं, विक्लित्यनुकूलः व्यापारः इति एकः अंशः। ओके, अन्यत् किं विशेषणं व्यापारे? व्यापारे विशेषणं कालः। कालः, कः कालः अत्र? वर्तमानकालः। वर्तमानकालिकः व्यापारः, विक्लित्यनुकूलः व्यापारः, वर्तमानकालिकः व्यापारः। अन्यत् किं विशेषणं व्यापारे? कर्ता। कर्ता, कः कर्ता? चैत्रः। चैत्रः, चैत्रकर्तृकः व्यापारः। एवं त्रयः पदार्थाः लब्धाः। चैत्रकर्तृकः, विक्लित्यनुकूलः, वर्तमानकालिकः व्यापारः। संख्या अस्ति, का संख्या? अत्र संख्या का संख्या? एकवचनं वा द्विवचनं वा बहुवचनं वा? एकवचनम्। एकवचनं। तत् कुत्र अन्वेति? तत् कर्ता, कर्तरि अन्वेति। अतः एकत्वसंख्यावच्छिन्नः चैत्रः, एकत्वसंख्यावच्छिन्न चैत्राश्रयः। चैत्रः अस्ति, सर्वं व्यापारः अन्ते अस्ति, अतः सः प्रधानं, यत् प्रधानं तदेव अन्ते भवति। व्यापारः कीदृशः? विक्लित्यनुकूलः व्यापारः, फलं व्यापारे अन्वेति। वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः, यतोहि कालः अपि व्यापारे अन्वेति। वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः। चैत्राश्रयः, चैत्रः कर्ता, कर्ता अपि व्यापारे अन्वेति। अतः चैत्राश्रयः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः। एकत्वम् इति संख्या तु चैत्रे अन्वेति। अतः एकत्वसंख्यावच्छिन्न यः चैत्रः, एकत्वसंख्यावच्छिन्न चैत्राश्रयः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः। अयं शाब्दबोधः। பிரயோகே संख्या வந்து கர்த்தாவோட சம்பந்தம் இருக்கும். கர்மணி பிரயோகே संख्या வந்து கர்மா கூட சத்தியம் பிரயோகம் சம்பந்தம் இருக்கு. ஆமா, எக்ஸாக்ட்லி. சோ இந்த லைன் இருக்கு, இதுதான் நம்ம शाब्दबोधः சொல்லுவோம். यदा शाब्दबोधः इत्युच्यते इदं वाक्यम् उद्दिश्यते। अत्र सर्वे अर्थाः तेषां परस्परसम्बन्धः च स्पष्टः। व्यापारः प्रधानं, विक्लित्तिः कालः कर्ता च व्यापारे अन्वेति, संख्या कर्तरि अन्वेति। अतः एकत्वसंख्या चैत्रः पचति इति वाक्यस्य वैयाकरणसिद्धान्ते शाब्दबोधः एवं भवति। एकत्वसंख्यावच्छिन्न चैत्राश्रयः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः इति शाब्दबोधः। चैत्रः तण्डुलान् अपाक्षीत् इति प्रयोगः। अत्र कथं शाब्दबोधः? पचति इत्यस्य लुङ्लकारः भूतकाले अपचत् इति यथा तथा अपाक्षीत् पक्ववान् इत्यर्थः। अत्र वदतु कथं शाब्दबोधः? अत्र व्यापारः अपाक्षीत् इति व्यापारः। कीदृशः व्यापारः? फलमस्ति तस्य विशेषणम्। இதுல வந்து संख्या வந்து आर्डर् तस्मिन्नेव क्रमे आदौ फलम् उक्तं। किं फलम्? विक्लित्यनुकूलः। विक्लित्तिः फलम्, अतः विक्लित्यनुकूलः व्यापारः। अनन्तरं कालः, कः कालः?
पास्ट् अपाक्षीत् इति भूतकालः कालः। तस्य कुत्र अन्वयः तत्र अन्वयः चैत्रः। चैत्रः भूतकालिकः इत्यर्थः वा चैत्रः इदानीं नास्ति इत्यर्थः वा भूतकालस्य चैत्रः तण्डुलान् अपाक्षीत् चैत्र कुक्ड रैस् भूतकालः चैत्रे वा अर्थात् चैत्रः अधुना नास्ति इत्यर्थः वा कुत्र तण्डुलाः इदानीं न सन्ति इति वा என்ன இப்போ இல்ல भूतकालः इत्युक्ते कस्य भूतकालः विवक्ष्यते पाकक्रिये இப்போ நடக்கிறதில்லைன்னு அர்த்தம் क्रियायाम् अन्वेति व्यापारे अन्वेति कालः सर्वदा व्यापारे एव अन्वेति अतः भूतकालिकः व्यापारः भूतकालिकः विक्लित्यनुकूलः व्यापारः अपरम् अनन्तरं संख्या तण्डुलान् बहुवचनं அது வந்து கர்மாவோட சம்பந்தம் இருக்கு எந்த சங்ख्या தண்டுலான் தண்டுலான்ங்கிற இதுல இருக்கிற சங்ख्या द्वितीया विभक्तेः சங்ख्या அபாக்ஷீத்ல சங்ख्या இருக்கா இல்லையா அபாக்ஷீத்ல சங்ख्या இல்ல இல்லையா பச்சதினா சங்ख्या இருக்கா இல்லையா एकवचनम् अपाक्षीत् एकवचनं तदेकत्वं कुत्र अन्वेति अपाक्षीत् चैत्रः चैत्रः अयमपि कर्तरिप्रयोगः दिस् इस् नाट् कर्मणि प्रयोगः अयमपि कर्तरिप्रयोगः अतः संख्या कर्तरि एव अन्वेति अतः एकत्वसंख्यावच्छिन्न चैत्राश्रयः भूतकालिकः विक्लित्यनुकूलः व्यापारः तण्डुलानां कुत्र अन्वयः तण्डुलानां चैत्रः इत्यस्य कुत्र अन्वयः पूर्वं पश्यामः तण्डुलः किं वाट् इस् तण्डुल तण्डुलः कर्म कर्म कुत्र अन्वेति फलं फले अन्वेति किं फलं पचति इति अपाक्षीत् फलं फलं किं पचति इति धातुः पच धातुना फलं किं विक्लिप्तिः विक्लिप्तौ तण्डुलः अन्वेति अतः एकत्वसंख्यावच्छिन्न चैत्राश्रयः भूतकालिकः व्यापारः विक्लित्यनुकूलः तण्डुलस्य विक्लित्तौ अन्वयः तण्डुलाश्रय विक्लित्यनुकूलः तण्डुलाश्रया या विक्लित्तिः तदनुकूलः व्यापारः बहुत्वसंख्या तण्डुलान् इत्यत्र तस्य कुत्र अन्वयः तण्डुलेषु अन्वयः बहुत्वसंख्यावच्छिन्न तण्डुलाश्रया या विक्लित्तिः तदनुकूलः व्यापारः புரியறதா you don't have to do it first time இத சொல்லணும்னு நான் சொல்லல but by the end of that varta prakarana you should be able to do this should understand it now किमस्ति अत्र व्यापारः it is simple अत्र क्लिष्टं किमपि नास्ति एतत् स्मर्तव्यम् if you remember this diagram you will be able to do the शाब्दबोध for everything कस्य कुत्र अन्वयः इति स्मर्तव्यं तावदेव டேபிள் வந்து நல்லா நீங்க கேக்கும்போது எனக்கு டக்குனு practice adu abhyasenaiv agacchati kintu kimapi klishtam nasti there is nothing difficult kim asti vyaparah pradhanam व्यापारे किम् अन्वेति फलम् अन्वेति अतः विक्लित्यनुकूलः व्यापारः कालः व्यापारे अन्वेति भूतकालिकः व्यापारः कर्ता व्यापारे अन्वेति चैत्राश्रयः व्यापारः एळुदुम्बोदु you can write it part by part fulla ore you don't have to give the whole sentence at once first vyaparaha eludanu I mean if you are trying to practice you have to first write vyapara then ella words tani taniya eludanu when you write everything separately and link it you will automatically get this sentence so moonu vandaduthu viklityanukulaha vyaparaha
भूतकालिकः व्यापारः चैत्राश्रयः व्यापारः इप्पो अपाक् शीट्ले एकत्व संख्या अस्ति कुत्र अन्वेति कर्तरि चैत्रे अन्वेति अतः एकत्व संख्यावच्छिन्न चैत्राश्रयः மீதி எல்லாம் இருக்கு भूतकालिकः विक्लित्यनुकूलः व्यापारः तण्डुलान् कुत्र अन्वेति फले अन्वेति अतः तण्डुलाश्रय विक्लित्तिः तण्डुलान्ले संख्या इरुक्कु बहुत्व संख्यावच्छिन्न तण्डुलाश्रय विक्लित्यनुकूलः व्यापारः भूतकालिकः एकत्व संख्यावच्छिन्न चैत्राश्रयः इट इज क्वैट सिंपल आना इंद संबंधः यः अस्ति तः सम्यक् ज्ञातव्यः व्याकरण सिद्धान्तानुगुणं फलं व्यापारश्च धात्वर्थः कर्तृकर्म संख्याकालाः तिङर्थाः व्यापारः प्रधानं फलं कर्ता कालश्च व्यापारे विशेषणं कर्म फले विशेषणं संख्या कर्तरि कर्मणि वा विशेषणं सो एतत् ज्ञायते चेत् शाब्दबोधः स्वयं कर्तुं शक्यः क्लियर् अस्तु क्लियर् इदानीं चैत्रेण तण्डुलाः पच्यन्ते इत्यस्ति चैत्रः तण्डुलान् पचति इति कर्तरि प्रयोगः चैत्रेण तण्डुलाः पच्यन्ते इति कर्मणि प्रयोगः अत्र कथं शाब्दबोधः पच्यन्ते इति व्यापारः तस्य फलं विक्लिप्तिः इति अतः अनन्तरं कथम् अन्वयः किं पदम् उपयोक्तव्यं विक्लित्यनुकूलः व्यापारः अनुकूलः व्यापारः संख्या कालः नेक्स्ट कालः कालः வந்து चैत्रेण तण्डुलाः पच्यन्ते वर्तमानकालः वर्तमानकालिकः व्यापारः वदतु वर्तमानकालिकः व्यापारः कालस्य चैत्रेण तण्डुलाः पच्यन्ते कर्तावोड सम्बन्धः कालस्य व्यापारेणैव सम्बन्धः அது மாறறதே இல்ல காலः எப்பவும் व्यापारத்துக்கு தான் व्यापारेण सम्बन्धः अतः पच्यन्तेயோட सम्बन्धः न பச்சந்தே உடன் இல்ல சி व्यापारங்கிறது இங்க தெரியாது சோ பச்சந்தேலயே இருக்கு காலமும் அங்கேயே இருக்கு व्यापारமும் அங்கேயே இருக்கு फलமும் அங்கேயே இருக்கு अतः व्यापारः इत्यनेन अन्वयः वर्तमानकालिकः व्यापारः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः संख्या पच्यन्ते इति अस्ति अतः बहुवचनम् अनन्तरं चैत्रेण इति एकवचनं पच्यन्ते इति बहुवचनं कुत्र अन्वेति तण्डुलाः इत्यस्य तण्डुलाः यतोहि अयं कर्मणि प्रयोगः अतः कर्मणा अन्वेति बहुत्वसङ्ख्यावच्छिन्न तण्डुल अनन्तरं कालः संख्या कर्ता चैत्रः कुत्र अन्वेति चैत्रेण तण्डुलाः पच्यन्ते कर्ता सर्वदा व्यापारे एव अन्वेति तत्र चिन्तनीयमेव नास्ति कालः व्यापारे फलं व्यापारे कर्ता व्यापारे यः कोऽपि प्रयोगः भवतु परस्परसम्बन्धः न भिद्यते सर्वदा कर्तुः व्यापारेणैव सम्बन्धः अतः चैत्राश्रयः व्यापारः चैत्राश्रयः वर्तमानकालिकः विक्लित्यनुकूलः व्यापारः तण्डुलानां कुत्र अन्वयः तण्डुलानां पच्यन्ते इत्यस्य न नाट् द वर्ड् कस्मिन् अर्थे अन्वयः पच्यन्ते इत्यस्य षड् अर्थाः सन्ति पच्यन्ते कर्मणि सी इफ् यू रिमेम्बर् यू कैन नॉट से पच्यन्ते तो हि पच्यन्ते इति किं धातुः तिङ् मिलित्वा पच्यन्ते तत्रैव षडर्थाः सन्ति तेषु कुत्र अन्वयः फले अन्वयः अतः विक्लित्तौ अन्वयः बहुत्वसङ्ख्यावच्छिन्न
तण्डुलाश्रय विक्लित्यनुकूलः विक्लित्यनुकूलः व्यापारः तण्डुलस्य विक्लित्तौ सम्बन्धः तण्डुलाश्रय विक्लित्ति बहुत्वसङ्ख्यायाः तण्डुलेषु अन्वयः बहुत्वसङ्ख्यावच्छिन्न तण्डुलाश्रय विक्लित्यनुकूलः व्यापारः वर्तमानकालिकः व्यापारः चैत्राश्रयः व्यापारः स च चैत्रः एकत्वसङ्ख्यावच्छिन्नः एवं बहुत्वसङ्ख्यावच्छिन्न तण्डुलाश्रय विक्लित्यनुकूलः वर्तमानकालिकः एकत्वसङ्ख्यावच्छिन्न चैत्राश्रयः व्यापारः इति शाब्दबोधः if you look at this and the kartari prayoga chaitraha tandulan pachati or chaitrena tandulaha pachyante ubhayatra shabda bodha samanaha there is no difference in shabda bodha because you are relating everything the same way everywhere you have the vyapara vartamana kalikaha chaitrashrayah viklityanukulah iti bhavatyeva tandulaha eva karma tatra bahutva sankhya ekatva sankhya chaitre atah प्रयोगः भिद्यते चेदपि शाब्दबोधः न भिद्यते so whether we say चैत्रः तण्डुलान् पचति or चैत्रेण तण्डुलाः पच्यन्ते समानः अर्थः एव अवगम्यते इति एकं मतम् अत्र वैयाकरणेष्वपि मतभेदाः विद्यन्ते कर्मणि प्रयोगे कथं शाब्दबोधः इति विषये किन्तु प्रायेण अयमेव सिद्धान्तः उभयत्रापि समानः शाब्दबोधः इत्येव अवगतः वैयाकरणानां सिद्धान्तः अवगतः भगिनि अग्रे मीमांसकानां नैयायिकानां सिद्धान्तः ज्ञातव्यः अयम् अस्माकं सिद्धान्तः किन्तु मीमांसकाः अन्यद् वदन्ति नैयायिकाः अन्यद् वदन्ति तद्वयं श्वः जानीमः अद्य एतावतालं श्वः एतत् पश्यामः श्वः 3:30 वा भगिनि आम् समाने समये अस्तु अस्तु भगिनि श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते